मत्कवचं श्रीगणेशाय नमः। ॐ अस्य श्रीपञ्चमुखहनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, पञ्चमुखविराट हनुमान देवता, ह्रीं बीजं, श्रीं शक्तिः, क्रौं कीलकं, क्रुं कवचं, क्रैं अस्त्राय फट् इति दिग्बन्धः। श्रीगरुड उवाच। अथ ध्यानं प्रवक्ष्यामि, शृणु सर्वाङ्गसुन्दर। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं द्रंष्टाकरालवदनं भुकुटिकुटिलेक्षणम्। अस्यैव।